आकारत्रयसम्पन्नाम् अरविन्दनिवासिनीम् अशेषजगदीश्यीत्रीं वन्दे वरदवल्लभाम्। कार्यक्रमस्यास्य आयोजकेभ्यः अग्रजकल्पेभ्यः आचार्यप्रवरेभ्यः श्रीमद्भ्यः देवनिरञ्जनवर्येभ्यः मम प्रणामाः विलसन्तु। इतरेभ्यः अपि दर्शकेभ्यः मम अभिनन्दनानि। सद्यः एव अस्माभिः राष्ट्रवासिभिः किञ्चन पर्व समाचरितं, नाम नवरात्रपर्व इति। तत्पर्व समुद्दिश्य सकलेभ्यः अपि राष्ट्रवासिभ्यः मम पक्षतः मङ्गलानुशासनानि विलसन्तु। इतोपि अयं कार्यक्रमः वस्तुतः बिहारप्रान्तस्य चम्पारण्यमिति क्षेत्रस्य जनैः संस्कृतभारतीपक्षतः समायोज्यते। अयं कार्यक्रमः बिहारे एव साम्प्रतं निर्वाचनं जायमानं वर्तते। अतः भवद्भ्यः सर्वेभ्यः अपि मतदातृभ्यः मम पक्षतः शुभकामनाः। भवद्भिः सर्वैरपि उत्तमः सर्वकारः चेष्यते इति अहं विश्वसिमि। मान्याः श्रोतारः, अद्यतनः अस्माकं विषयः वर्तते राजनीतिः राष्ट्रस्य विकासाय। सर्वादौ अयमेव प्रश्नः समुपतिष्ठते यत् कोऽयं राजनीतिपदार्थः। अस्मिन् प्रश्ने समुदिते सति प्रोच्यते यत् राज्ञां नीतिः इति राजनीतिः एतादृशे विग्रहे कृते सति अयमेव अर्थः समायाति यत् प्राचीनकाले राज्ञां काचित् एतादृशी व्यवस्था आसीत्। अनया व्यवस्थया सर्वाणि कार्याणि सम्पाद्यन्ते स्म। अतः एतत् पदं ततः आरभ्य अद्यावधि अस्माभिः श्रूयमाणं वर्तते। तावत् विग्रहपदं शब्दस्यास्य विचार्यते चेत् तर्हि राजनीतिः इति समस्तं पदं वर्तते। राज्ञां नीतिः इति राजनीतिः। अत्र उत्तरपदं वर्तते नीतिः इति। अस्य पदस्य यदि समुचितः विग्रहः क्रियते चेत् पाणिनीयधातुगणे कश्चन धातुः वर्तते णीयप्रापणे इति। तस्य अवशिष्टं रूपं नी इति भवति। अतः नी इत्यस्मात् धातोः स्त्रियाम् इक्तिन् प्रत्यये कृते सति नीतिः इति पदं सिद्ध्यति। अत्र केनचित् प्रश्नः उपस्थाप्येत यत् नीतिः इत्यत्र स्त्रियाम् इक्तिन् इत्यनेन सूत्रेण इक्तिन् प्रत्ययः कुतः, गुरोश्च हलः इत्यनेन सूत्रेण इक्तिन् प्रत्ययः कुतो न स्यात्। तर्हि
गुरोश्च हलः इत्यस्मिन् सूत्रे हलः इति पदस्य उच्चरितत्वात् नी इति धातोः हलन्तत्वाभावात् गुरोश्च हलः इत्यनेन सूत्रेण स्त्रियां तिन् प्रत्ययः न भवति, अपितु स्त्रियां तिन् इत्यनेन सूत्रेण तिन् प्रत्ययः भवति। अतः राजनीतिः नीतिः इति पदं तिन् प्रत्ययान्तः स्त्रीलिङ्गः शब्दः वर्तते। राष्ट्रस्य विकासाय इति राष्ट्रस्य इति एकं पदं, विकासाय इति अपरं पदं। तर्हि राष्ट्रपदं यदि अस्माभिः सविस्तरं समवलोक्यते चेत् तर्हि राष्ट्रं राज्रीति धातोः ष्ट्रन् प्रत्यये कृते सति राष्ट्रम् इति पदं सिद्ध्यति। विग्रहपक्षः विचार्यते चेत् राजते इति राष्ट्रं, राजते अनेन इति राष्ट्रं कुतो न स्यात्? तर्हि राजते इति राष्ट्रम् अयमेव विग्रहः समुचितः वर्तते। भवतु। तर्हि राजनीतिः इति कीदृशी स्यात्? तर्हि अस्मिन् प्रश्ने उपस्थाप्यमाने सति उच्यते यत् राष्ट्रस्य विकासाय स्यात्, समाजस्य विकासाय स्यात्, देशस्य च विकासाय स्यात्। यतोहि राजनीतेः बहुविधानि रूपाणि अस्माभिः साम्प्रतं द्रष्टुं शक्यन्ते। कैश्चित् नेतृभिः भिन्ना एव राजनीतिः चिन्त्यते, कैश्चित् भिन्ना एव राजनीतिः चिन्त्यते। भिन्नभिन्नविचारवतां जनानां भिन्ना भिन्ना राजनीतिः इति पदस्य परिभाषा अस्माभिः साम्प्रतं द्रष्टुं शक्यते। अयम् एकः पक्षः। इतोपि यदि पक्षान्तरम् अस्माभिः विचार्यते चेत् प्राचीनकाले राज्ञां पुत्राः गुरुकुलेषु स्थित्वा विद्याध्ययनं कुर्वन्ति स्म। शास्त्राणि अपि तैः अधीयन्ते स्म। शास्त्राणि अधीत्य यदा तेषां राज्ये प्रवेशः भवति स्म, ते राजनीतिज्ञाः इति यदा जनैः तेषां संज्ञा विधीयते, तदानीमेव ते राज्यस्य तावत् राजा भवन्ति स्म। भवतु। तर्हि अस्माकं भारते तावत् बहूनि सङ्घटनानि सन्ति। यदा वयं भारतम् इति पदम् उच्चारयामः तर्हि अस्माकं मनस्सु अयमेव प्रश्नः जागर्ति यत् भारतम् इति भारतस्य कीदृशं स्वरूपं? तर्हि अखण्डं भारतमेव अस्माकं मनस्सु अवतरति। अखण्डभारतस्य स्वरूपम् अस्माकं मनस्सु समायाति, समवतरति। तर्हि कीदृशम् अखण्डं भारतम् इति चेत् कालान्तरे बहुभिः राजनीतिज्ञैः भारतस्य खण्डः कृतः इति सर्वैः अस्माभिः ज्ञायते एव, परन्तु अद्यत्वेपि अस्माभिः अखण्डं भारतम् इत्येव कल्प्यते। राजनीतिः इति पदम् इतोपि यदि विस्तरेण अस्माभिः विचार्यते चेत् अस्माकं स्मृतिग्रन्थेषु पुनः इतोपि
नीतिग्रन्थेषु राजनीतेः स्वरूपम् अस्माभिः सविस्तरं लब्धुं शक्यते। यथा याज्ञवल्क्यस्मृतौ अध्यायत्रयं वर्तते। आचाराध्यायः, व्यवहाराध्यायः, प्रायश्चित्ताध्यायः। तस्यामपि स्मृतौ राजनीतेः स्वरूपं सविस्तरं निरूपितं वर्तते महर्षिणा। इतोपि यदि लोकव्यवहारे प्रचलिता राजनीतिः अथ च तस्याः राजनीतेः कीदृशं स्वरूपं, तर्हि अस्माभिः उद्धरणत्वेन पञ्चतन्त्रनामा कश्चन ग्रन्थः अस्माभिः लभ्यते। तत्र कश्चन राजा अमरशक्तिनामा अतीव चिन्तातुरः स्वीयायां सभायाम् एकदा उपविष्टः आसीत्। तर्हि कैश्चित् विद्वद्भिः सः राजा पृष्टः, अयि भोः राजन्, भवान् कुतो वा एतावान् चिन्तातुरः दृश्यते? भवतः चिन्तायाः किं कारणं? तर्हि सः राजा वदति, सर्वानपि विदुषः सः राजा वदति, मान्याः, मम 3 पुत्राः सन्ति। त्रयोपि पुत्राः अतीव मन्दमतयः सन्ति, अतीव मूर्खाः सन्ति। यद्यपि एते साम्प्रतं युवानः सञ्जाताः सन्ति, तेषां विषये एव अहम् अतीव चिन्तातुरः वर्ते। तर्हि कश्चन मन्त्री अपि तस्मिन् राज्ये, राज्ञः कश्चन मन्त्री सुमती नाम तत्रैव निवसति स्म। सः मन्त्री राजानं प्रोवाच, अयि भोः राजन्, भवता चिन्ता न क्रियताम्। अस्माकमेव राज्ये कश्चन महान् सुधीः निवसति। तेन विदुषा भवतां 3 पुत्राः अतीव शास्त्रज्ञाः करिष्यन्ते। अतः भवता चिन्ता न क्रियतामेव। तर्हि राजा मन्त्रिणं वदति, भवान् तर्हि तं विदुषम् अस्मिन् राज्ये आनयतु। तर्हि मन्त्री गत्वा तं विदुषम् आनयति। विदुषः नाम वदति विष्णुशर्मा इति। विष्णुशर्मा नाम सः विद्वान् अतीव शास्त्रज्ञः, नीतिनिपुणः, आचारज्ञश्च आसीत्। तर्हि तं विद्वांसम् आहूय सः सुमतिनामा मन्त्री राजानं वदति, भवान् इदानीं एनं विद्वांसं स्वीयां समस्यां वदतु इति। तर्हि अमरशक्तिनामा राजा सर्वमपि स्वीयं वृत्तान्तं तस्मै श्रावितवान्। तं विद्वांसं, विष्णुशर्मा नामानं विद्वांसं श्रावितवान्। तर्हि सः विष्णुशर्मा नामा विद्वान् राजानं सम्बोधयति, राजन्, इदानीं चिन्ता विनिर्मुक्तो भव त्वम्। अहं सद्यः एव भवतः पुत्रान् सुशिक्षितान्, नीतिनिपुणान् करिष्यामि। अतः इदानीं भवता खेदः न क्रियतामेव। सः विष्णुशर्मा नामा विद्वान् राजानं प्रतिजानीते, राजानं प्रतिशृणोति। अहं 6 मासेषु एव भवतः 3 पुत्रान्
नीतिनिपुणान् करिष्यामि, तर्हि राजा विष्णुशर्मनामानं ब्राह्मणं प्रतिशृणोति, अहं भवते 100 ग्रामान् दास्यामि, यदि भवान् मदीयान् पुत्रान् नीतिनिपुणान् करोति चेत्। तर्हि सः विष्णुशर्मनामा विद्वान् अतीव सरलः लोलुपरहितः आसीत्। सः तत्सर्वं न भवतु इति राजानं प्रोवाच, अहम् एवमेव निःशुल्कमेव भवतः पुत्रान् सुशिक्षितान् करिष्यामि, अतः भवतः चिन्ता गमिष्यति। तर्हि सः विष्णुशर्मनामा विद्वान् राज्ञः 3 पुत्रान् वने नीत्वा 6 मासेषु एव नीतिनिपुणान् अकरोत्। पञ्चतन्त्रग्रन्थं सः तत्रैव निर्मितवान्। विष्णुशर्मनामा विद्वान् पञ्चतन्त्रं तत्र तावत् एतादृशं वर्तते: मित्रभेदः, मित्रप्राप्तिः, काकोलूकीयं, लब्धप्रणाशः, अपरीक्षितकारकम् इति पञ्चतन्त्रग्रन्थं निर्माय तान् सर्वानपि पुत्रान् सः पाठितवान्। अतः कतिपयेषु एव दिनेषु ते समेऽपि राज्ञः पुत्राः अतीव धीमन्तः सञ्जाताः। एवं भवति राजनीतेः स्वरूपं। नाम यावत् नीतिनिपुणाः शास्त्रज्ञाः जनाः न भवन्ति स्म प्राचीनकाले, तावत् तेभ्यः किमपि राज्यम् अथवा समाजस्य दायित्वं दातुं नैव शक्यते स्म। इतोपि अस्माकं नीतिज्ञैः महापुरुषैः साम्प्रतं भारतस्य कल्पना कृता आसीत्। तेषां यदि नाम स्वीकरोमि चेत् भवद्भिः सर्वैरपि ज्ञायते एव। डॉक्टर श्यामाप्रसाद मुखर्जी वा स्यात्, पंडित दीनदयाल उपाध्यायः वा स्यात्। एवमेव एतेषां स्वप्नः आसीत् नूतनराष्ट्रस्य कल्पना। अस्माकं राष्ट्रं पुनः तादृशमेव स्वरूपं प्राप्नुयात् यथा अस्माकं राष्ट्रस्य प्रतिष्ठा समग्रेऽपि विश्वे आसीत्। अतः एतैः सर्वैरपि राष्ट्रभक्तैः एतादृशी कल्पना विहिता आसीत्। सा कल्पना अद्यत्वे अस्माभिः साकाररूपं धृतवती सा कल्पना इति अस्माभिः द्रष्टुं शक्यते, दृश्यते च। एवमेव 19वीं शताब्द्यां कश्चन स्वामी विवेकानन्दः अतीव राष्ट्रभक्तः, अतीव विद्वान्, अस्माकं राष्ट्रे समुत्पन्नः। तेन स्वामिना विवेकानन्देन समग्रेऽपि राष्ट्रे, समग्रेऽपि विश्वे अस्माकं राष्ट्रस्य गौरवं वर्धितवान्। स्वामिनो विवेकानन्दस्य बाल्यकालस्य नाम आसीत् नरेन्द्रः इति। 19वीं शताब्द्याम् एकः सः नरेन्द्रः आसीत् यः समग्रेऽपि विश्वे अस्माकं भारतस्य प्रतिष्ठां वर्धितवान्। अद्यापि अस्माभिः द्रष्टुं शक्यते अस्माकं प्रधानमन्त्रिणो नाम अपि नरेन्द्रः एव अस्ति। सम्प्रत्यपि अस्माकं देशः समग्रेऽपि विश्वे गौरवं प्राप्नुवन्नस्ति। अतः एतादृशैः राष्ट्रभक्तैः
स्वस्मै स्वल्पं समाजाय सर्वम् इति भावनया कार्यं क्रियमाणम् अस्ति अहर्निशम्। इत्युक्ते वसुधैव कुटुम्बकम् इति एतेषु अयमेव भावः वर्तते। इममेव भावम् ऊरीकृत्य अहर्निशं भारतमातुः सेवां कुर्वन्तो वर्तन्ते एते राष्ट्रभक्ताः। बहूनि तादृशानि कार्याणि सम्पन्नानि सद्यः एव अस्माभिः द्रष्टुं शक्यते। अद्यत्वे कश्मीरजनाः अतीव प्रसन्नाः दृश्यन्ते। इतोपि अयोध्यासन्दर्भः स्यात्। समग्रेपि देशवासिनः अतीव प्रफुल्लिताः समवलोक्यन्ते। एवं समर्पणभावः यदा भवति तेन राजनीतेः का परिभाषा इति अस्माभिः अवलोकयितुं शक्यते। अतः राजनीतिः राष्ट्रस्य विकासाय स्यात्। कथमिति चेत् राष्ट्रस्य विकासाय इत्युक्ते राजनीतेः इतोपि इतरे प्रकाराः भवितुं शक्नुवन्ति। यथा अस्माभिः वाल्मीकीयरामायणं पठितमेव स्यात्। तत्र कश्चन प्रसङ्गः समायाति। रावणस्य सभायां कश्चन कालनेमि नाम राक्षसप्रवरः आसीत्। सः राक्षसप्रवरः क्षणे एव रूपं परिवर्तयितुं शक्नोति स्म। विविधासु कलासु सः निपुणः आसीत्। इत्युक्ते तदपि स्वरूपं राजनीतेः एव स्यात्, परन्तु सा राजनीतिः राष्ट्रस्य विकासाय नास्ति, अपि तु समाजस्य हानिः भवति तया राजनीत्या। जनानां यत्र हननं भवति सा राजनीतिः वस्तुतः राजनीतिः न प्रोच्यते। पश्यतु, यदा सः कालनेमिः रावणस्य सभायां वसति स्म, विविधासु विद्यासु सः निपुणः सन् अतीव वेगेन कुत्रापि गन्तुं शक्नोति स्म। यदा लक्ष्मणः मूर्छितः अभवत् तदानीं कश्चन आगत्य हनुमन्तं सूचितवान् यत् तत्र किञ्चन औषधं वर्तते, भवान् तत्र गत्वा आनयतु। तर्हि रावणः कालनेमिम् आहूय वदति, भवान् विविधासु कलासु निपुणः अस्ति, अतः तत्र गत्वा हनुमन्तम् अवरुणद्धु। तर्हि सः तत्र आगत्य किं करोति? विविधया कलया रूपं परिवर्तयति। क्षणे एव भिन्नं रूपं धरति। कालान्तरे एव भिन्नं रूपं सः स्वीकरोति। तर्हि हनुमानपि अतीव निपुणः आसीत्, परन्तु हनुमतः राजनीतिः भिन्ना आसीत्। समाजस्य कल्याणाय आसीत्। तस्य राक्षसस्य राजनीतिः जनानां हननाय आसीत्, राष्ट्रस्य खण्डनाय आसीत्, देशस्य खण्डनाय आसीत्, समाजस्य हान्यै आसीत्। अतः उभयोः अपि राजनीतौ भेदः वर्तते। राजनीतिः उभयत्रापि वर्तते। राजनीतेः स्वरूपं भिन्नं भिन्नं वर्तते, परन्तु उभयोः हनुमत् कालनेम्योः तत्र राजनीतिः भिन्ना भिन्ना वर्तते। हनुमतः राजनीतिः तावत् समाजस्य रक्षणाय वर्तते, लक्ष्मणस्य प्राणानां संरक्षणाय वर्तते। कालनेमेः तावत् राजनीतिः राष्ट्रस्य विनाशाय वर्तते। एवमेव अस्माभिः शिक्षा प्राप्यते। सम्प्रति अपि अस्माकं समाजे बहवः तादृशाः सन्ति
ये क्षणे एव यदा तेषां कार्यं समायाति तर्हि तैः रूपं ध्रियते। धौतवस्त्रं धृत्वा सः कालनेमिः किं कृतवान्? श्रीरामनाम संकीर्तनं कृतवान्, यज्ञोपवीतं धृतवान्, तिलकादिकं सर्वमपि सः विधाय रामार्चने संलग्नः सन् अतीव तत्र महत्या कलया हनुमन्तं वञ्चयितुं सः समुद्यतः आसीत्। सम्प्रति अपि अस्माभिः तादृशेभ्यः जनेभ्यः सावधानैः भाव्यम्। तादृशाः एव जनाः अस्माकं समाजस्य कल्याणं कर्तुं शक्नुवन्ति, ये मनस्यन्यत् वचस्यन्यत् कर्मण्यन्यत् दुरात्मनः मनस्सेकं वचस्सेकं कर्मण्येकं महात्मनः। एतादृशी भावना यस्य अन्तः वर्तते, मनसि एकं तेषां वचसि अपि एकं तत्त्वमेव तिष्ठति, तादृशाः महात्मानः एव अस्माकं समाजस्य कल्याणं कर्तुं शक्नुवन्ति। पुनः येषां मनसि किञ्चित् भिन्नमस्ति, वचसि किञ्चित् भिन्नमस्ति, अन्तः किञ्चित् भिन्नमस्ति, बहिः किञ्चित् भिन्नमस्ति, तादृशाः जनाः अस्माभिः अतीव गभीरतया द्रष्टव्याः। ये अस्माकं राष्ट्रस्य हानिं कुर्वन्ति, तेषां राजनीतिः विकासाय न, अपि तु ह्रासाय इति वक्तुं शक्यते। यतोहि ते क्षणे एव रूपं परिवर्तयन्ति। यदा तैः कार्यं सम्पाद्यते, कार्यसमाप्त्यनन्तरं तेषां रूपं भिन्नं भवति। अतः अस्माकं राष्ट्रं तावत् सुरक्षितं स्यात्, तादृशः एव राजा अस्माभिः चेतव्यः। अद्यत्वे व्यवस्था काचित् भिन्ना एव अस्ति। अद्यत्वे राजानः न भवन्ति, संविधानपद्धतिः वर्तते। अद्यत्वे संविधानं सर्वेषां कृते समानमेव उपदिशति। अतः अस्माकं संविधानं सुरक्षितं स्यात्, अस्माकं समाजः सुरक्षितः स्यात्, अस्माकं राष्ट्रं सुरक्षितं स्यात्, अस्माकं देशः सुरक्षितः स्यात्। तादृशः अस्माभिः जनः, जननायको वा चेतव्यः। नो चेत् अस्माभिः दृश्यते, श्रूयते च कौरवपाण्डवगाथा। तावत् पाण्डवाः किं चिन्तयन्ति स्म? तेषां लक्ष्यमासीत् अस्माकं राष्ट्रं सुरक्षितं स्यात्, जनाः अतीव निर्भीकतया विचरन्तु। तेषां राजनीतिः इत्युक्ते तेषां राजनीतेः स्वरूपं भिन्नमेव आसीत्। तत्रैव पक्षान्तरम् अस्माभिः दृश्यतां। कौरवानां राजनीतिः तावत् भिन्ना एव आसीत्। अतः एतादृशानि उद्धरणानि अस्मत्समक्षं तावत् दृश्यन्ते। अतः अस्माभिः राष्ट्रवासिभिः अतितरां सावधानैः भाव्यम्, येन अस्माकं समाजः, अस्माकं राष्ट्रम्, अस्माकं देशः पुनः खण्डितः न स्यात्। पंडित दीनदयाल उपाध्यायः इति कश्चन अस्माकं महान् विचारकः आसीत्। तेन सर्वदा प्रोच्यते स्म, भारत माता इति पदं यदा उच्चार्यते तर्हि कश्चन भिन्नः एव भावः अस्माकं मनस्सु समुपतिष्ठते। यदि मातृ इति पदं त्यक्त्वा केवलं भारतम् इति उच्चार्यते चेत् एवं प्रतीयते यत् कश्चन भूखण्डः वर्तते, तत्र अधिका प्रीतिः न दृश्यते इव।
अतः तस्य भिन्नः एव भावः आसीत्। नूतनराष्ट्रस्य कल्पना भारतमातुः गौरववर्धनं कथं स्यात् इति तस्य अहर्निशमेतदेव चिन्तनम् आसीत्। तस्य स्वप्नः अद्यत्वे सफलायितः दृश्यते। यद्यपि अद्यत्वे सः नैव अस्ति अस्माकं पार्श्वे एतत् सर्वमपि द्रष्टुं, परन्तु तस्य स्वप्नः सफलायितः दृश्यते। वयं साक्षीभूताः स्मः। अतः एवम् इतोपि अस्माभिः द्रष्टुं शक्यते। अस्माकं पूर्वप्रधानमन्त्री अटल् बिहारी वाजपेयी महोदयः अपि राष्ट्राय अतीव समर्पितः आसीत्। सः अहर्निशं कष्टं सोढ्वा अपि राष्ट्राय समर्पितः आसीत्। तस्यापि अयमेव भावः आसीत् यत् अस्माकं राष्ट्रं पुनः तादृशं गौरवं प्राप्नुयात्, पुनः खण्डितं न स्यात्, भारतमातुः प्रतिष्ठा समग्रेऽपि विश्वे तथैव स्यात् यथा अस्माकं ऋषिमहर्षिकाले आसीत्। अस्माकं राष्ट्रमेव तथा वर्तते यत्र एतावन्ति शास्त्राणि सन्ति, तेषु सर्वेषु अपि शास्त्रेषु अस्माभिः राष्ट्रस्य कल्पना, राजनीतिकल्पना, राजनीतिव्यवस्था अस्माभिः द्रष्टुं शक्यते। इतोपि पुराणानि सन्ति। पुराणेषु तत्र उद्धरणत्वेन यथा कैश्चित् जनैः भिन्ना एव राजनीतिः क्रियते, तेषां मतमेव भिन्नं भवति, तादृशं किञ्चन उद्धरणम् अस्माभिः इतोपि लब्धुं शक्यते। यथा देवासुरसङ्ग्रामः इति अस्माभिः सर्वैरपि श्रुतः एव स्यात्। देवासुरसङ्ग्रामः इति तत्र किं भवति, यदा समुद्रमन्थनं भवति तदा असुराः किं कुर्वन्ति, तेषां तत्र अयमेव भावः भवति, जनानां हानिः कथं स्यात्, पुनः समाजस्य खण्डनं कथं स्यात् इति तेषां राजनीतिः आसीत्। पुनः तत्रैव पक्षान्तरे देवानां राजनीतिः भिन्ना एव आसीत्। इत्युक्ते अस्माकं सृष्टेः प्रलयः न स्यात्, अस्माकं सृष्टिः अतीव सुरक्षिता स्यात् इति देवानां ध्यानम् आसीत्। अतः पक्षद्वयमपि मिलित्वा समुद्रमन्थनं कृतवत्। तत्र पुच्छभागं तावत् असुराः गृहीतवन्तः। सर्पेण समुद्रमन्थनम् अभवत्, अतः पुच्छभागं ते स्वीकृतवन्तः। अग्रभागं च देवैः, पुच्छस्य अग्रभागः देवैः स्वीकृतः। अतः सर्वत्रापि असुराः सज्जनाः इति भवन्ति। एते जनाः अस्माभिः नितरां परिचेतव्याः, ये अस्माकं राष्ट्रस्य हानिम् इच्छन्ति, अस्माकं समाजस्य खण्डनम् इच्छन्ति, देशस्य तावत् गर्तके पातनं भवतु, एतादृश विचारधारावन्तः जनाः सन्ति। तादृशाः जनाः अस्माभिः नितरामेव दूरीकर्तव्याः, ये अस्माकं राष्ट्रस्य हानिं कर्तुम् उद्यताः सन्ति। अपि च एवमेव साम्प्रतं पुनः प्राचीनकाले राजनीतिः इति पदं भिन्नभिन्नपरिभाषां धरति। अद्यत्वे काचित् व्यवस्था एव भिन्ना वर्तते। इत्युक्ते नूतनं राष्ट्रं जायमानमस्ति,
नवीनभारतं जायमानमस्ति। दिनप्रतिदिनं विकासः दृश्यते। सर्वकारः अतीव समर्पणभावेन कार्यं कुर्वन् अस्ति। कश्चन वैश्विकः व्याधिः जायमानः वर्तते। अस्यामपि परिस्थितौ जनाः अतीव प्रसन्नाः दृश्यन्ते। समग्रेपि राष्ट्रभक्ताः राष्ट्रवासिनः स्वीयं दायित्वं वहन्ति, सर्वकारस्य साहाय्यं कुर्वन्ति। सर्वकारोऽपि नैजं त्यक्त्वा परकीयं स्वीकृत्य परकीयभावनया स्वस्मै स्वल्पं राष्ट्राय सर्वम् इति भावनया कार्यं कुर्वन् वर्तते। अतः अस्माकं देशः, अस्माकं राष्ट्रं नूनमेव वर्धमानं वर्तते। अतः अस्माभिः सर्वैरपि राष्ट्रवासिभिः मिलित्वा गन्तव्यं। संहतिः कार्यसाधिका इति वाक्यम् अस्माभिः श्रूयते एव। संगच्छध्वं संवदध्वं सं वो मनांसि जानतां देवाभागं यथा पूर्वे संजानाना उपासते। इत्युक्ते संघटने एव शक्तिः वर्तते। संघटनम् अस्माभिः तादृशं निर्मातव्यं, संघटनस्य स्वरूपं तादृशं वर्तेत येन संघटनेन समाजस्य विकासः स्यात्, राष्ट्रस्य विकासः स्यात्। तस्य संघटनस्य स्वरूपं तावत् अन्तः एक प्रकारकमेव स्यात्, बहिस्तावत् समानमेव स्यात् तस्य स्वरूपम्। अतः तादृशानि संघटनानि अस्माभिः निर्मातव्यानि। तादृशी संहतिः अस्माभिः न निर्मातव्या, यया संहत्या राष्ट्रस्य क्षतिः स्यात्। अतः भवद्भ्यः सर्वेभ्यः अपि पुनः एकवारं राष्ट्रवासिभ्यः मम पक्षतः गतस्य पर्वणः सद्यः एव किञ्चन पर्व गतं, पुनरेकवारं शुभकामनाः। विशिष्य श्रोतृभ्यः मम श्रोतॄणामहम् अभिनन्दनानि करोमि। इतोपि एकवारं बिहारप्रदेशेभ्यः मम शुभकामनाः। तत्र उत्तमं सर्वकारं ये चेतुम् इच्छन्ति ते तादृशाय एव सर्वकाराय, उत्तमाय सर्वकाराय मतदानं कुर्युः इति मम आशा वर्तते। अतः पुनरेकवारं भवद्भ्यः सर्वेभ्यः अपि शुभकामनाः विलसन्तु। जयतु भारतं, जयतु संस्कृतम्।